मुष्टि प्रकारेण पर्यक्ष नागादि परिमृज्य नागादि परिमृज्य ओम अग्नये नमः अग्नये नमः ऊतवहाय नमः उदासिने नमः उदासिने नमः कृष्णवर्त्मने नमः कृष्णवर्त्मने नमः देवमुखाय नमः देवमुखाय नमः सप्तदिक्वाय नमः सप्तदिक्वाय नमः वैश्वानराय नमः वैश्वानराय नमः जातवेदसे नमः जातवेदसे नमः मध्ये श्रीयज्ञपुरुषाय नमः मध्ये श्रीयज्ञपुरुषाय नमः इत्येतैर्नमोऽन्तैः पूर्वतः प्रकृते प्रदक्षिणाकारमष्टदिक्ष्वायतनमक्षतैरलङ्कृत्य इत्येतैर्नमोऽन्तैः पूर्वतः प्रभृते प्रदक्षिणाकारमष्टदिक्ष्वाध्यायतनम् अक्षतैरलङ्कृत्य अलङ्करणानन्तः प्रागाय प्रदक्षिणाकारं दक्षिणोत्तरैरुत्तरादरैः प्रागुदग्रैः दर्भैरग्निम्बरितृणाते अलङ्करणानन्तः प्रागादि प्रदक्षिणाकारं दक्षिणोत्तरैरुत्तरादरैः प्रागुदग्रैः दर्भैरग्निं परितृणाते राच्यामुदग्रैः राच्यामुदग्रैः दक्षिणस्य प्रागग्रैः दक्षिणस्य प्रागग्रैः प्रतिष्ठामुदग्रैः उत्तरस्य प्रागग्रैः उत्तरेणाग्निं प्रागग्रहं द्वादशदर्भस्तस्तेर्य उत्तरेणाग्निं दशाङ्गुलेषु द्वादशदर्भेषु दग्गस्तेर्य एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकोदश द्वादश दर्भास्तगस्तेर्य तेषु दैवपात्राणि द्वन्द्वन्यञ्चे तेषैव पात्राणि द्वन्द्वन्यञ्चे द्रव्याज्यस्थाल्या मोक्षणपूर्णपात्रे स्वामिति पाठक्रमेण दक्षिणवामहस्तभ्यमादाय प्रयुनक्ते पाठक्रमेण दक्षिणवामहस्ताभ्यमादाय प्रयुनक्ते अनन्तर्दर्भौ तलिजर्याव्यवं समावप्रच्छिन्नाग्रौ दर्भौ तृणं काष्ठं अन्तर्धाय तृणं काष्ठं वान्तर्धाय छेदते नानकेन अपौपस्पृश्य पवित्रं कुर्यात् छेदते नानकेन अपौपस्पृश्य पवित्रं कुर्यात् पवित्रं कुर्यात् पवित्रे प्रादेशमात्रे समित् पवित्रे प्रादेशमात्रे त्रिगुणविद्वान् त्रिगुणाः परिदयैते त्रिगुणाः परिदयैते पवित्रसमितित्म परिधिप्रमाण पवित्रसमितित्वपरिधिप्रमाण पवित्रमद्वे सम्रुज्य पवित्रमते समृज्य ताने प्रोक्षणपात्रे निधाय लोकाने प्रोक्षणपात्रे निधाय अपरेणाग्निं पवित्रं दलिते पात्रे अपानीय अपरेणाग्निं पवित्रं दलिते पात्रे अपानीय उत्तानयोरस्तयोमुष्टोपनिष्ठिताभ्यां मुदगग्रे गृहीत्वा उत्तानयोरस्तयोर्नुष्टोपनिष्ठिताभ्यां मुदगग्रे गृहीत्वा राजेस्त्रिरोद्भूय पात्राणि कृत्वा विद्वञ्च विसृज्य सर्वपवित्रेण हस्तेन प्रोक्षते पात्रं दक्षिणतो निधाय हे पवित्रे पूर्णपात्रे निधाय पूर्णपात्रमादाय अक्षतोदकं निषिञ्च पूर्वोदप्लवनं कृत्वा मुखसममधृत्य उत्तरेणे तं दशाङ्गुलेषु द्वादश दर्भेषु साधयित्वा उत्तरेणाग्निं दशाङ्गुलेषु द्वादशदर्भेषु साधयित्वा अष्टभिर्दर्भे प्रजाद्य एक द्वे त्रीणि चतुर्थ पञ्च षट् सप्त अष्टभिर्दर्भे प्रसाद्य दक्षिणतोग्ने ब्राह्मणदर्भेषु साधयित्वा ब्रह्मेशो दक्षिणतोग्ने ब्राह्मणदर्भेषु निषाद्य भावे ब्रह्मायतने पवित्रग्रन्थिं वित्रस्य ब्रह्मायतने श्री प्रवीण नामधेयस्य श्रीमती सुधाराणी नामधेयस्य अर्षित नामधेयस्य कुटुम्बानाम् आयुः आरोग्य ऐश्वर्य विद्युत्तम निवारणार्थं जन्म नक्षत्र जन्मराशि नाम नक्षत्र नामराशि
जन्म जातक दोष परिहारार्थं ब्रह्म निर्माणादासे नमस्ते ब्रह्मन् ब्रह्मणे नमस्ते ब्रह्मन् ब्रह्मणे नमस्ते ब्रह्मन् ब्रह्मणे इदमासनम् इदमर्चनम् इदमासनम् इदमर्चनम् इत्यासनम् दत्त्वार्चयेत् इत्यासनम् दत्त्वार्चयेत् हे पवित्रे आज्यपात्रे निधाय हे पवित्रे आज्यपात्रे निधाय आज्यं विलाप्य विलीनमपज्ञावदिश्रित्य विलीनमप्यज्ञावदिश्रित्य पवित्रं दरिताय वाज्यं निरोप्य तरिन्दादुहिते पात्रे वाच्यस्थाल्यमाज्यं निरोप्य पवित्रनादि हेरुदे चोङ्गारा निरोप्य वेषदिश्रित्य फलतातृणीरावधोत्य वेदर्भाग्रे प्रचित्य रक्षण्य आज्यपात्रे प्रत्यस्य आजपाते प्रत्यस्य चरणसहस्रपर्यग्निं कृत्वा चरणासात्रिवर्यग्नि कृत्वा उदकोद्वास्य उदकोद्वास्य प्रत्योह्य अङ्गारां प्रत्योह्य द्रव्यं पवित्रभ्यं पुरस्तादारभ्यं निर्घट्य दारुव्याघट्य समाप्तिरेव पुनराहारमाच्यत्रोद्भूय पुनराहारमाज्यस्थिर्भूय पवित्रमन्त्रिं मिश्रस्य पवित्रमिश्रस्य अपौपस्पृश्य अपौपस्पृश्य प्रहरते रागक्रमग्रौ प्रहरते सर्वे सहस्रं दक्षिणहस्ते नादाय सर्वे सहस्रं दक्षिणे हस्ते नादाय रामेण रामेण जोहा युगपत्प्रतिदाप्य योगपत्प्रतिदाप्य वामकनिष्ठिकानामिकः संयोजोहं गृहीत्वा वामकनिष्ठिकानामिकः संयोजोहं गृहीत्वा तस्योपरि स्रवम् तत्रैरं तरतोऽप्याकारकं सरतो बिलमपि समाहारं मूले दण्डमित्युक्रमणः सम्पृष्टेन अग्रैरन्तरतोऽभ्यागारकं सर्वतो विलमपि समाहारं मूले दण्डमित्रमेण धारयित्वा जोहमग्रैरन्तरतोऽभ्यागारकं राज्यमध्ये बाह्यतः बाह्यतः प्रतिच्यन्मूले दण्डमित्रमेण सुवत्तदर्भैरेवं सम्रुज्य न संवृष्टेन संस्पर्शयते समसंवृष्टेन सद्गस्पर्शयते प्रतिदाप्य परिधाप्य निधाय दर्भाग्निदग्गस्पर्शाग्नौ प्रहरते विप्रमादाय परिकरणादन्तः परिधीं परिदधाते तविष्टम्बश्चादुतगग्रे अणीयातुं सन्धीर्घम् मध्यमपरिधेरुपरिहृतः प्रागग्रम् अनिष्टकं ह्रस्व मध्यमपरिधेदात्तादुत्तरतः प्रागग्रम् मध्यमपरिधेदपरितस्तादुत्तरतः प्रागग्रम् समिद्वयम् अस्तेन गृहीत्वा समिद्वयम् अस्तेन गृहीत्वा मध्यमपरिधिमुपस्पृश्य पुरस्तादूर्ध्वे आधारसमितावादधाते आग्नेयमेका अनुमतेर्मन्यस्वेते पश्चादुदेशेन सरस्वतेर्मन्यस्वेते दक्षिणतः प्राचीन सरस्वतेर्मन्यस्वेति उत्तरतः प्राचीन पश्चादेशेन सरस्वतेर्मन्यस्वेति उत्तरः प्राचीन देवसवितप्रसवेते समन्ततोऽग्निं पाणिना परिषिञ्चते इद्ममलङ्कृत्य स्वयमलङ्कृतः ब्रह्माण्डमलङ्कृत्य इद्मं गणयित्वा सविदमेकामवशिष्य शेषान् पञ्चदश इद्मान् निर्धार्य एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकोदश द्वादश त्रयोदश चतुर्दश पंचदशयुद्धान् विरविहाय अस्मिन् कर्मणे ब्रह्मन् निर्माणादास्ये अस्मिन् कर्मणे ब्रह्मन् निर्माणादास्ते आदत्वे सर्वज्ञातोपविश्य प्रजापतये धम्मः प्रक्षेपणमुहूर्तः सुमुहूर्तः चित्रगृह्णन्तः प्रक्षेपणमुहूर्तः सुमुहूर्तः चित्रगृह्णन्तः
ध्रुवेणाज्यमाधाय तोष्णे ध्रुवेणाज्यमादाय शुचिगृहीत्वा एवकं सर्वे एवकं सर्वे प्रजापति मनसा ध्यायन् प्रजापति मनसा ध्यायन् दक्षिणाभ्राजमुजन्नो सन्तदा ज्योतिष्मत्यर्वा सर्वाणि शुद्धात्तानि शब्दस्पर्शयन्नो स्वाहाकारमाकारयते दक्षिणाप्राञ्चमजोगं सन्तति ज्योतिष्मत्याग्नौ सर्वाणि काष्ठानि सग्गस्पर्शयन् स्वाहाकारमाकारयते वायुव्यादाग्नेयान्तं प्रजापतये नमः वायुव्यादाग्नेयान्तं प्रजापतये नमः शोचाजेनासेनो दक्षिणं परिसन्धे मन्ववृत्तेन्द्र मनसा ध्यायन् मनसा ध्यायन् राजमुदञ्च नैऋत्यादीशानान्तम् इन्द्राये इदं नमः जमाजभागो सुचाजोते स्वाहा स्वाहा उत्तरपूर्वदेशे अग्नये नमः उत्तरपूर्वदेशे अग्नये नमः सोमाय स्वाहा सोमाय स्वाहा दक्षिणपूर्वदेशे सोमाय नमः पूर्वदेशे सोमाय नमः अग्नये स्वाहा अग्नये स्वाहा मध्ये ज्योतिर्होते अग्नये नमः यातोपदेशं प्रदानाहुतिर्जो यातो ॐ शान्ति शान्ति शान्तिः